ॐ श्रीमहागणाधिपतये नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री वेदपुरुषाय नमः। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। ॐ वर्धयैनमेनं वर्धय वर्धयैनं महते महत एनं वर्धय वर्धयैनं महते एनं महते महत एनमेनं महते सौभगाय सौभगाय महत एनमेनं महते सौभगाय महते सौभगाय सौभगाय महते महते सौभगाय विश्वे विश्वे सौभगाय महते महते सौभगाय विश्वे सौभगाय विश्वे विश्वे सौभगाय सौभगाय विश्व एनमेनं विश्वे सौभगाय सौभगाय विश्व एनं विश्व एनमेनं विश्वे विश्व एनमन्वन्वेनं विश्वे विश्व एनमनो एनमन्वन्वेनमेनमनुमदन्तु मदन्त्वन्वेनमेनमनुमदन्तु अनुमदन्तु मदन्त्वन्वनुमदन्तु देवा देवा मदन्त्वन्वनुमदन्तु देवाः मदन्तु देवा देवा मदन्तु मदन्तु देवाः देवा इति देवाः। शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति।